वाक्यकारं वररुचिं भाष्यकारं पतंजलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। नमः सर्वेभ्यः। अत्र समुपस्थितान् आचार्यान् नरेश महोदयान् नमस्कृत्य अन्यान् सर्वानपि विदुषः प्रणम्य निर्धारित विषयम् आश्रित्य यथामति यथाशास्त्रं विचारयामः। मूलग्रन्थः अस्ति सर्वादयश्च पञ्चत्रिंशत्। सर्व विश्व उभ उभय अतर अतम अन्य अन्यतर इतर स्व स्व एम सम सीम पूर्व परावर दक्षिणोत्तरा पराधराणि व्यवस्थायां समज्ञाति धनाख्यायाम् अंतरं बहिर्योगोपसंज्ञानयोः यत् यद् एतत् इदम् अदस् एतद्वि स्मत् अस्मत् भवतु किम्। तत्र उभशब्दो द्वित्व विशिष्टस्य वाचकः। अतएव नित्यं द्विवचनान्तः इति विचारः कर्तव्यः अस्ति। सर्वादयश्च पञ्चत्रिंशत्। केनचिदुक्तं यत् सर्वादीनि सर्वनामानि इत्यस्य स्थाने सर्वार्थवाचकानि यानि तानि सर्वनाम संज्ञानि स्युः एवं वक्तुं शक्यते। सर्वादिगणे पाठस्य किं प्रयोजनमस्ति तर्हि सर्वार्थवाचकाः नाना शब्दाः सन्ति, समेषां सर्वनाम संज्ञा इष्टा नास्ति। तस्मात् सर्वादिगणः पठितः अस्ति, तस्य च परिगणनं कृतम्। एतानि एव सर्वार्थवाचकानि सर्वनाम संज्ञानि भवन्ति। अन्ये सर्वार्थवाचकाः शब्दाः सन्ति, ते सर्वनाम संज्ञाः न भवन्ति। अत्र भट्टोजी दीक्षितैः पञ्चत्रिंशत् इति पदस्य प्रयोगः कृतः। तत्र कः समासः इत्यस्मिन् विषये तत्र ग्रन्थेषु कश्चित् विचारः अस्ति। तस्मात् भट्टोजी दीक्षितैः अत्र कः समासः इति प्रतिपादनं कृतम्। बालमनोरमादौ अपि तदेव अस्ति। पञ्च च त्रिंशच्च इति पञ्चत्रिंशत् समाहारद्वन्द्वसमासः अस्ति। अथवा पञ्चाधिकाः त्रिंशत् इति पञ्चत्रिंशत् मध्यमपदलोपी समासः अस्ति। तत्र मध्यमपदलोपी समासः इत्युक्ते तत्पुरुषः अस्ति। तदा केनचिदुक्तम् एकं सूत्रमस्ति संख्यायास्तत्पुरुषस्योपसंख्यानम्। अनेन सूत्रेण डच् प्रत्ययः क्रियते। संख्यान्तः यः तत्पुरुषः भवति तस्मात् डच् प्रत्ययः भवति। तर्हि पञ्चत्रिंशत् इत्यत्र यदि वयं तत्पुरुषं स्वीकुर्मः तर्हि डच् प्रत्ययस्य आपत्तिः अस्ति। कस्य आपत्तिः अस्ति? डच् प्रत्ययः स्यात् तर्हि पञ्चत्रिंशत् इति प्रयोगस्य सिद्धिः कदापि न स्यात्। डच् भविष्यति चेत् ते लोपादिकं स्यात्। अतः यदि अत्र मध्यमपदलोपी समासः अस्ति, तत्पुरुषः अस्ति चेत् डच् प्रत्ययः कुतो न इति प्रश्नः समायाति। तस्मात् अत्र तत्पुरुषः न स्वीकर्तव्यः, अपि तु द्वन्द्वः एव स्वीकर्तव्यः इति यदि कश्चित् वदेत् तर्हि
तथा तेन न वक्तव्यम्। कुतः? तत्रैव एकं वार्तिकमस्ति अन्यत्राधिकलोपात्। यत्र अधिक शब्दस्य लोपः अस्ति ततः भिन्न तत्पुरुषे एव डच् भवति। यत्र अधिक शब्दस्य लोपः अस्ति तद् भिन्न स्थले एव डच् प्रत्ययः भवति। अधिक पदस्य यत्र लोपः अस्ति तत्र डच् प्रत्ययः न भवति। 35 इत्यत्र तु अधिक शब्दस्य लोपः अस्ति न वा, अतः डच् प्रत्ययः न भवति। एवं च अत्र द्वन्द्वः अपि स्वीकर्तुं शक्यते, तत्पुरुषः अपि स्वीकर्तुं शक्यते, कोऽपि क्लेशः नास्ति। शाक्वार्थिवादीनां सिद्धये उत्तरपद देवप्रियः देवपूजको ब्राह्मणः देवब्राह्मणः किमुदाहरणमस्ति? तर्हि देवब्राह्मणः इत्यस्य अर्थः कः अस्ति? देवपूजकश्चासौ ब्राह्मणः इति देवब्राह्मणः। शाकपार्थिवः शाकप्रियः चासौ पार्थिवः इति शाकपार्थिवः। अन्यत्राधिकलोपात् तस्मात् 35 इत्यस्य उभयथापि व्याख्यानं संभवति। द्वन्द्वः अपि संभवति, तत्पुरुषः अपि संभवति, अर्थः तुल्यः अस्ति, अर्थेपि भेदः अस्ति। अवगतम्? ततः परम् उभ शब्दः सर्वादिगणे पठितः अस्ति, किन्तु अयम् उभ शब्दः द्वत्वविशिष्टस्य अर्थस्य वाचकः अस्ति। उभ शब्दः द्वत्वविशिष्टस्य अर्थस्य वाचकः अस्ति, तस्मात् नित्यं द्विवचनान्तः अस्ति। यथा द्विशब्दः अस्ति, द्वि इत्यस्य द्वत्वविशिष्टः इत्यर्थः अस्ति, अतः द्विशब्दात् न एकवचनं भवति न वा बहुवचनं भवति। द्वत्वविशिष्टस्य वाचकः अस्ति चेत् सर्वदा द्विवचनमेव भवति। तथैव उभौ उभ शब्दः अपि द्वत्वविशिष्टस्य अर्थस्य वाचकः अस्ति, तस्मात् अयं शब्दः अपि नित्य द्विवचनान्तः अस्ति। अतः द्विवचने एव अस्य शब्दस्य प्रयोगः भविष्यति, एकवचने बहुवचने वा अस्य शब्दस्य प्रयोगः न भविष्यति। यथा केचन शब्दाः एवं भवन्ति। दारा शब्दः अस्ति, दारा शब्दः यद्यपि प्रत्येकं वाचकः अस्ति, द्वत्वविशिष्टस्य अथवा बहुत्वविशिष्टस्यैव वाचकः दारा शब्दः नास्ति, किन्तु शास्त्रे तथैव तस्य शब्दस्य विषये अस्ति यत् सः शब्दः नित्य बहुवचनान्तः अस्ति। अतः मैथिली तस्य दाराः, मैथिली दाराः इदं मैथिली इत्यस्य विशेषणम् अस्ति। मैथिली शब्दात् एकवचनमेव अस्ति, किन्तु विशेषणवाचकात् बहुवचनम् अस्ति। तर्हि दाराः नाना न सन्ति, एका एव दारा अस्ति। दारा अस्ति इति न वक्तव्यम्, एका इत्युक्ते दाराः सन्ति, किन्तु विशेष्यं यद् भवति तत् तस्य एकवचनमेव भवति। दाराः रामस्य दाराः मैथिली अस्ति, मैथिली इत्यनुसारं तत्र वचनं भविष्यति। यथा शतं
ब्राह्मणाः गच्छन्ति। अत्र शतं यद्यपि बहुत्व विशिष्टस्य अर्थस्य वाचकः अस्ति, किन्तु तस्मात् एकवचनमेव, किन्तु विशेषवाचकं बहुवचनं भवति। किन्तु दारा शब्द विषये एवं दारा शब्दः नित्य बहुवचनान्तः अस्ति, तस्य विशेषवाचकम् एकमपि भवितुम् अर्हति यदि तत्रापि द्वौ त्रयः वा बालाः अथवा महिलाः सन्ति चेत् द्विवचनं बहुवचनमपि विशेषवाचकात् भवितुम् अर्हति। यथा दशरथस्य तिस्रः दाराः, तदा क्लेशः नास्ति, किन्तु रामस्य दाराः मैथिली एका एव अस्ति। अतः दाराः इति बहुवचनान्तं, किन्तु मैथिली इति बहुवचनान्तं न भवति। तदा यदि कश्चित् वदेत् दारा शब्दः यदि एकस्याः एव वाचकः अस्ति चेत् बहुवचनं कथं? तर्हि यदा द्वेकयोर्द्विवचनैक बहुवचने इति सूत्रमस्ति न वा, तस्य यदा भवन्तः शेखरं पठिष्यन्ति तत्र एवं लिखितमस्ति यत् इदं शरीरम् अस्ति, अस्य शरीरस्य वाचकः नीरज शब्दः अस्ति। शरीरमिदम् अवयवानां समूह विशेषः अस्ति न वा, अवयवगत संख्या उद्भूता अस्ति चेत् एकस्य नीरजस्य कृते अपि नीरजाः आगच्छन्ति इति प्रयोगः कर्तुं शक्यते। यथा अत्र मम गुरवः समागताः, एकः एव आचार्यः आगतः आसीत् तथापि बहुवचनस्य प्रयोगः क्रियते न वा, किन्तु बहुवचनस्य प्रयोगः बहुत्व विवक्षायामेव भवति। तत्र तु बहुत्वं विवक्षितं नास्ति, एकः एव कश्चित् जनः आगतः अस्ति, तर्हि आचार्यः आगतः अस्ति, तर्हि आचार्याणां सर्वेपि अवयवाः आगताः सन्ति इति विवक्षा भवति। अतः एकस्य जनस्य कृते अपि बहुवचनस्य यदा प्रयोगः भवति तदा तत्र ये अवयवाः सन्ति तेषां संख्या यदा उद्भूता भवति तदर्थं बहुवचनं क्रियते। पूजायां बहुवचनम् एवं किमपि सूत्रमस्ति वा? पूजायां बहुवचनम् अस्ति, पूजायां बहुवचनं केन सूत्रेण उक्तं? तर्हि तस्य अयमेव अभिप्रायः शेखरे दर्शितः अस्ति। तथैव अत्र उभशब्दविषये कश्चित् विचारः अस्ति। उभशब्दः द्वित्वविशिष्टस्य वाचकः अस्ति, अतः नित्यं द्विवचनान्तः अस्ति। अत्र प्रश्नः भवति, यदि अयम् उभशब्दः नित्यं द्विवचनान्तः अस्ति चेत् सर्वादिगणे अस्य पाठस्य किं प्रयोजनम्? सर्वनाम संज्ञाम् उद्दिश्य यानि कार्याणि विहितानि तानि एकवचने वा सन्ति बहुवचने वा सन्ति। जसासि बहुवचने अस्ति, सर्वनाम्नः स्मै ङसिङ्गयोः स्मात् स्मिनौ आमि सर्वनाम्नः सुट्। तर्हि जसासि बहुवचने, सर्वनाम्नः स्मै एकवचने अस्ति, ङसिङ्गयोः स्मात् स्मिनौ इदमपि एकवचने अस्ति, आमि सर्वनाम्नः सुट् इदमपि बहुवचने अस्ति। तर्हि उभशब्दस्य रूपाणि कथं भवन्ति? उभौ उभौ उभाभ्याम् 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 उभयोः उभयोः। तर्हि एतानि रूपाणि सर्वनाम संज्ञां विना अपि सम्भवन्ति न वा? तर्हि सर्वनाम संज्ञायाः यदि किमपि फलं नास्ति चेत् सर्वादिगणे उभशब्दस्य पाठस्य किं फलम्? तर्हि केनचित् उक्तम् एवं नास्ति, अन्यानि अपि प्रयोजनानि सन्ति। कारकप्रकरणे एकं सूत्रमस्ति, सर्वनाम्नः तृतीया च केन हेतुना वसति, कस्य हेतोः। तर्हि
अनेन सर्वनाम्ना तृतीया भवति। हेतुवाचक शब्दस्य प्रयोगः अस्ति चेत् तृतीया भवति। अतः उभाभ्यां हेतुभ्यां वसामि, उभयोः हेतोः वसामि। अतः कश्चित् वक्तुं शक्नोति सर्वनाम्नस्तृतीया च इति सूत्रेण तृतीया स्यात् षष्ठी च उभशब्दात् स्यात्, तदर्थम् उभशब्दस्य सर्वनाम संज्ञा अपेक्षिता अस्ति। अवगतम्? किं सूत्रमस्ति? सर्वनाम्नस्तृतीया च, तेन सूत्रेण तृतीया भवति, षष्ठी च भवति। सापि कस्मात्? सर्वनाम संज्ञकात् शब्दात्। अतः तत्र तृतीया यथा स्यात् तदर्थम् उभशब्दस्य सर्वनाम संज्ञा कृता। तदा अस्माभिः वक्तुं शक्यते तद् असाधारणं फलं नास्ति। तृतीया प्रकारान्तरेणापि भवितुम् अर्हति। तत्रैव एकं वार्तिकम् अस्ति, निमित्त पर्याय प्रयोगे सर्वासां प्रायदर्शनम्। निमित्त पर्यायवाचकाः ये शब्दाः सन्ति तेषां प्रयोगे सर्वाः अपि विभक्तयः भवन्ति। किं निमित्तं वसति, केन निमित्तेन वसति, कस्मै निमित्ताय वसति, कस्मात् निमित्तात् वसति, कस्य निमित्तस्य वसति, कस्मिन् निमित्ते वसति। अर्थः एकः एव अस्ति, किं निमित्तं वसति, किन्तु प्रथमा द्वितीया तृतीया चतुर्थी पंचमी षष्ठी सप्तमी सर्वा अपि विभक्ति तत्र भवति। एवं च सर्वनाम्नस्तृतीया च इति सूत्रम् अस्ति, किन्तु उभशब्दस्य सर्वनाम संज्ञा न स्यात् चेदपि निमित्त पर्याय प्रयोगे सर्वासां प्रायदर्शनम् इति वार्तिकेन तृतीया भविष्यति। अतः तदर्थमपि सर्वनाम संज्ञायाः किमपि फलं नास्ति। अतः उभ किं निमित्त पर्याय प्रयोगे सर्वासां विभक्तीनां दर्शनं भवति। अध्ययनेन हेतुना वसामि, अध्ययनेन भोजनेन निमित्तेन वसामि इति भवति। अन्न शब्दस्य तु सर्वनाम संज्ञा नास्ति, किन्तु निमित्त पर्यायस्य प्रयोगः अस्ति। हेतुना, हेतुना वसामि, तत्र विशेषणं किम् अस्ति? अन्नम्। अतः अन्नेन हेतुना वसामि। इत्युक्ते प्रथमा न भविष्यति। कुतः? प्रायदर्शनम् अस्ति, प्राय इति पदमस्ति न वा, अतः प्राय प्रयोगेण उभशब्दात् प्रथमा द्वितीया अपि भविष्यति। एवं च अन्येन हेतुना वसामि इति प्रयोगः भवति। अन्न शब्दस्य तु सर्वनाम संज्ञा नास्ति, तर्हि अन्न शब्दस्य सर्वनाम संज्ञां विनापि निमित्त पर्याय प्रयोगे सर्वासां प्रायदर्शनम् इति वार्तिकेन यथा तृतीया भवति, तथैव उभाभ्यां हेतुभ्यां वसामि इत्यत्रापि तेन वार्तिकेन तृतीया भविष्यति न वा। अतः तृतीया साधनाय उभशब्दस्य सर्वनाम संज्ञायाः किमपि फलं वक्तुं न शक्यते। तर्हि किमर्थं तस्य उभशब्दस्य सर्वनाम संज्ञा विहिता इति प्रश्नः समुदेति। तस्यैव उत्तरम् अत्र भट्टोजीदीक्षितः ददाति। तत्र उभशब्दो दुत्वविशिष्टस्य वाचकः, अतएव नित्यं द्विवचनान्तः, तस्य इह पाठस्तु उभकौ इत्यकजर्थः। अकच् प्रत्ययः कर्तव्यः अस्ति। उभकौ इति प्रयोगः साधनीयः अस्ति। का प्रयोगः साधनीयः अस्ति? उभकौ इति प्रयोगः कथं भवति? उभ शब्दात् अव्यय सर्वनाम्नाम् अकच् प्राप्तेः इत्यनेन अकच् भवति, तेन उभक
तस्मात् द्विवचने उभकौ इति प्रयोगः सिद्ध्यति। एवं च उभकौ इत्यस्मिन् प्रयोगे अकच प्रत्ययः यथा स्यात् तदर्थम् उभ शब्दस्य सर्वादिगणे पाठः स्वीकृतः अस्ति, तस्य च सर्वनाम संज्ञा स्वीकृता अस्ति। अकच प्रत्ययः अपि अव्ययेभ्यः भवति, सर्वनाम संज्ञकेभ्यः भवति। उभ शब्दः अव्ययं तु नास्ति, तर्हि कथम् अकच स्यात्? सर्वनाम संज्ञा कर्तव्या। अधुना पश्यन्तु, अत्र ग्रंथकारः वदति उभ शब्दः द्वित्व विशिष्टस्य वाचकः अस्ति। महाभाष्ये भाष्यकाराः लिखन्ति अथोभस्य सर्वनामत्वे कोऽर्थः, अथोभस्य अथ उभस्य सर्वनामत्वे कोऽर्थः किं फलम्? उभस्य सर्वनाम संज्ञायाः किं फलम्? तर्हि उभस्य इत्यत्र किं वचनमस्ति? षष्ठेकवचनं। भट्टोजी दीक्षिताः किं वदन्ति? तर्हि भाष्यकारः तु एकवचने प्रयोगं करोति। अनुकरणम् इत्यस्य कः अभिप्रायः? यदि कश्चित् भवन्तं पृच्छति यदि कश्चित् पृच्छति उह शब्दः द्वित्व विशिष्टस्य वाचकः अस्ति, नित्यं द्विवचनान्तः अस्ति, ततश्च भाष्यकृद्भिः भाष्ये एकवचने प्रयोगः कृतः अस्ति, अथोभस्य सर्वनामत्वे कोऽर्थः इति भाष्यस्य वार्तिकमस्ति, तर्हि तत्र एकवचनस्य प्रयोगः कथम्? उपशब्दः द्वित्व विशिष्टस्य, तर्हि कस्य वाचकः तत्र? उह शब्दस्य प्रधानम् अर्थः इति केन उक्तम्? महाभाष्यं पठितं भवतीभिः, भवती वक्तुं प्रभवति। पश्यन्तु, अयं प्रश्नः सर्वत्र समायाति। शुभ पूजायाम् इति सूत्रं पठितं वा? सुः इति प्रथमान्तम् अस्ति न वा? शुभ पूजायाम् इति सूत्रं न पठितं वा? तत्र शुः इत्यत्र विसर्गः अस्ति न वा? अपि हि पदार्थ संभावनान्वसर्गगरः अपि हि, तत्र प्रथमा विभक्ति अस्ति न वा? अनुर्लक्षणे, अनुर्, तर्हि अनु इति प्रथमान्तम् अस्ति न वा? तर्हि अनु शब्दस्तु अव्ययसंज्ञा अस्ति, तर्हि अनुः लक्षणे इति कथं वक्तुं शक्यते? किन्तु अस्ति न वा? अनुकरणेन किं वक्तुम् इच्छति तद् वदतु भवान्। अभेद विवक्षायाम् अनुकरणम् अस्ति चेत् किं भवति? भेद विवक्षायाम् अनुकरणम् अस्ति चेत् तत्र भेद विवक्षायाम् अनुकरणं स्वीक्रियते चेत् तेन किं भविष्यति? एवं मास्तु, एवं अस्माभिः वक्तव्यम्। उभ शब्दः द्वित्व विशिष्टस्य वाचकः अस्ति। उभ शब्दः द्वित्व विशिष्ट वाचकस्य उभ शब्दस्य सर्वनाम संज्ञा अस्ति, किन्तु वार्तिके यः उभ शब्दः अस्ति सः कस्य वाचकः अस्ति? उभ शब्दस्य वाचकः अस्ति, द्वित्वस्य वाचकः नास्ति। अथोभस्य सर्वनामत्वे कोऽर्थः, अर्थात उभ शब्दस्य सर्वनाम संज्ञायाः किं फलम् इति भगवान् भाष्यकारः पृच्छति। तत्र उभौ बालकौ गच्छतः, अत्र उभ शब्दस्य अर्थः कः अस्ति? द्वौ बालकौ गच्छतः।
किंतु भाष्ये यः उपशब्दः अस्ति तस्य द्वौ इति अर्थः नास्ति, अपि तु उपशब्दः इत्येव अर्थः अस्ति। अतः उपशब्दः यदा द्वत्वविशिष्टस्य अर्थस्य वाचकः भवति तदानीं तस्य सर्वनाम संज्ञा अस्ति, तस्मात् द्विवचनं च भवति। किंतु सूत्रेषु तु भाष्ये यः उपशब्दः अस्ति तस्य अर्थः अस्ति उपशब्दः एव, तस्य कः अर्थः अस्ति। अतः तस्य तदानीं सः द्वत्वविशिष्टस्य वाचकः। अथोभस्य सर्वनामत्वे कोऽर्थः इत्यत्र उपशब्दः कस्य वाचकः अस्ति, उभस्य अर्थात उपशब्दस्य सर्वनाम संज्ञायाः किं फलम् इति पृच्छति। अतः तदानीं सः उपशब्दस्य वाचकः अस्ति, द्वत्वविशिष्टस्य वाचकः नास्ति। यथा भुवो बुग् लुङ् लिटोः, भुवो बुग्, भुवो इत्यस्य कः अर्थः अस्ति, भूधातोः, भू, तर्हि भूधातोः प्रातिपदिक संज्ञा भवति वा, भुवो बुक् लुङ् लिटोः इति सूत्रं पठितं न वा। भुवो बुक् अस्य कः अर्थः, भूधातोः युगागमः स्यात्, अयमेव अर्थः अस्ति न वा। तर्हि कश्चित् वक्तुं शक्नोति भो धातोस्तु प्रातिपदिक संज्ञा न भवति, भवति वा, कुतः न भवति, अधातु इति उक्तमस्ति। तर्हि भुवः इत्यत्र षष्ठी विभक्ति कथम्, तर्हि इदम् उत्तरं देयम्। तत्र भू इत्य भुवः भुवो बुग् लुङ् लिटोः इत्यस्मिन् सूत्रे भू इत्यस्य अर्थः अस्ति भूधातोः। तत्र भू शब्दः सत्तारूप क्रियायाः वाचकः नास्ति। भूधातोः धातु संज्ञा कदा भवति, यदा क्रियावाचकः भवति। यदा क्रियावाचकः तदा प्रातिपदिक संज्ञा न भविष्यति। किंतु सूत्रस्थस्य भूशब्दस्य अर्थः अस्ति भूधातोः भुगागमः भवति। अतः तस्य कः अर्थः अस्ति, भूधातुः इति अर्थः अस्ति, सत्तार्थः। तस्मात् तस्य धातु संज्ञा एव नास्ति। धातु संज्ञा नास्ति चेत् अधातुः इति निषेधः न भविष्यति। तत्र तु देवदत्त पदेन अर्थस्यैव बोधः भवति। किन्तु देवदत्ताय, अत्र देवदत्तस्य अकारस्य देवदत्तस्य दीर्घः संजातः, देवदत्तस्य। तर्हि अत्र देवदत्त पदस्य कः अर्थः, देवदत्त पुरुषस्य दीर्घः संजातः। वयं कुर्मः नाम देवदत्तस्य गृहे किं प्रयोजनं, तत्रापि देवदत्त शब्देन सह देवदत्त विशिष्ट अवयवभूतस्य साक्षात् ग्रहणं भविष्यति। सत्यं, लोके तु भवति एव, परन्तु अत्र कथं न। भोः भुवो बुग् लुङ् लिटोः शास्त्रे यदा भवान् वदति देवदत्तं पूजय, देवदत्तं लिख, तर्हि भवान् किं करिष्यति। अत्र देवदत्त शब्दस्य कः अर्थः, विष्णुं पूजय, विष्णुम् उच्चारय, तर्हि कस्य उच्चारणं करिष्यति, शब्दस्य। तथैव भुवो बुग् लुङ् लिटोः इत्यस्मिन् सूत्रे भू इत्यस्य अर्थः अस्ति भूशब्दस्य। देवदत्तः भवति, अत्र भू इत्यस्य अर्थः कः अस्ति, सत्ता। अतः कदाचित् शब्दः स्वार्थस्य बोधकः भवति, कदाचित् स्व आनुपूर्व्याः एव बोधकः भवति। सूत्रेषु ये शब्दाः प्रयुक्ताः सन्ति ते तु स्वस्वरूपस्य बोधकाः भवन्ति। गुगागमः सत्ता क्रियायाः कर्तव्यः नास्ति। गुगागमः कस्य कर्तव्यः अस्ति, भू इत्याकारक शब्दस्य गुगागमः कर्तव्यः अस्ति। एवं च भू शब्दस्य धातु संज्ञा कदा भवति, यदा तस्य सत्ता अर्थः,
यदा भू शब्दस्य भू इत्येव अर्थः अस्ति तदा तस्य तथैव अनु इत्यस्य अव्ययसंज्ञा कदा भवति? यदा तस्य अनुगच्छति, अनुपठति, अनुहरति इत्यादौ अनुशब्दस्य ये अर्थाः सन्ति तेषां वाचकः भवति चेत् अव्ययसंज्ञा भवति। किन्तु अनुशब्दस्य अनु इत्येव अर्थः अस्ति चेत् अव्ययसंज्ञा। अनुर्लक्षणे इत्यस्मिन् सूत्रे अनु इत्यस्य कः अर्थः अस्ति? अनु इत्याकारक शब्दस्य कर्म प्रवचनीय संज्ञा भवति। अतः अनुर्लक्षणे इत्यस्मिन् सूत्रे अनु शब्दः अनुपरः एव अस्ति, स्वस्वरूपस्य एव वाचकः अस्ति, स्वार्थस्य वाचकः। अतः तस्य तदानीम् अव्ययसंज्ञा नास्ति। तर्हि अव्ययसंज्ञा नास्ति चेत् प्रातिपदिक संज्ञा तु अस्त्येव, तस्मात् विभक्ति आगच्छति, अनु इति प्रयोगः भवति। ततश्च अनुर्लक्षणे इत्यादौ कथं प्रथमा विभक्ति तस्याः लुक् कुतो न? तर्हि वक्तव्यम् अत्र अनुशब्दः अव्ययसंज्ञा नास्ति। कुतः अव्ययसंज्ञा नास्ति? यदा स्वार्थपरः भवति तदा अव्ययसंज्ञा भवति। स्वस्वरूपस्य बोधकः अस्ति चेत् अव्ययसंज्ञा। बहूनि उदाहरणानि भुवो भुग्लुङ् लिटो इत्यादौ सन्ति। तथैव उभशब्दः यदा द्वित्वविशिष्टस्य वाचकः अस्ति तदा द्विवचनं भवति, किन्तु उभशब्दस्य उभशब्दः इत्येव अर्थः अस्ति चेत् एकवचनमेव। बहुवचनस्य किमपि फलं नास्ति, तस्मात् एकवचनमेव वक्तव्यम्। अवगतम्? वस्तुतः आ इ उण् इति सूत्रं पठामः, तत्रापि एते विषयाः आगच्छन्ति। भवद्भिः किञ्चित् स्मृतं, किन्तु तत्र अभेदानुकरणपक्षः भेदानुकरणपक्षः तेन अत्र समाधानं न भवति। विभक्ति कुतो न? आ इ उण् इत्यत्र विभक्तिः नास्ति। कुतः? निर्विभक्तिकस्य प्रयोगः तु न क्रियते। अथवा अत्रैव पठतु, सर्व विभक्ति अस्ति वा? सर्व, विश्व, उभ, उभय। तर्हि कथं निर्विभक्तिकस्य प्रयोगः कथम्? अपदस्य प्रयोगः क्रियते वा? तर्हि यदि कोऽपि भवन्तं पृच्छति यत् अयं तु अशुद्धः पाठः अस्ति, भट्टोजी दीक्षितः निर्विभक्तिकं पदं लिखति, तर्हि किं समाधानं देयम्? तेन किं? तेन किम्? सर्वशब्दस्य बोधकः भवति चेदपि तु विभक्तिस्तु भविष्यति भोः। कुत्र लिखितमिदम्? एवं वक्तव्यम्। गणे यः सर्वशब्दः पठितः अस्ति सः कस्य अनुकरणम् अस्ति? अस्माभिः यस्य सर्वशब्दस्य प्रयोगः क्रियते तस्य अनुकरणं भवति। अनुकरणे यदा अभेदानुकरणपक्षः अङ्गीक्रियते तदा तस्य प्रातिपदिक संज्ञा एव न भवति। प्रातिपदिक संज्ञा न भवति। ततश्च विभक्ति कथम् आगमिष्यति? अतः अत्र तस्य प्रातिपदिक संज्ञा एव नास्ति। अभेदानुकरणपक्षे तत्र अर्थवत्वं नाङ्गीक्रियते, तस्मात् प्रातिपदिक संज्ञा नास्ति, अतः विभक्ति नागता। यदि कोऽपि सर्वः विश्वः एवं पठति चेत् तेषाम् असाधुत्वं वा? तर्हि तेषाम् असाधुत्वमपि वक्तुं तदानीं भेदानुकरणपक्षः स्वीकर्तव्यः। भेदानुकरणपक्षे अर्थवत्वं भवति, विभक्तिश्च भवति। अभेदानुकरणपक्षे अर्थवत्वं न भवति,
विभक्तिश्च न भवति। इदं वक्तव्यम्। सर्वनाम संज्ञा तो न भविष्यति, यतो हि भेदानुकरण पक्षो वा भवेत् अभेदानुकरण पक्षो वा भवेत्। सः कस्य बोधकः अस्ति? सर्वशब्दस्य बोधकः अस्ति। सर्वनाम संज्ञा तो न भविष्यति, किन्तु प्रातिपदिक संज्ञा तो भविष्यति। तर्हि विभक्तिस्तु स्यात्। स्वरूपस्य बोधकत्वम् अस्ति चेत् विभक्तिस्तु भवेत्। सर्वत्रैव गणेषु निर्विभक्तिकाः पाठाः सन्ति। तेषां संगतिः कस्मिन् पक्षे सम्भवति? अभेदानुकरण पक्षे सम्भवति। अस्तु, तर्हि द्वित्व विशिष्टस्य अर्थस्य वाचकः अस्ति, तस्मात् नित्यं द्विवचनान्तः अस्ति। तर्हि सर्वनाम संज्ञायाः फलं किम् अस्ति? तर्हि अकच प्रत्ययस्य सिद्धिः एव उपशब्दस्य सर्वनाम संज्ञायाः फलमस्ति, अन्यत् किमपि फलं तदा कोऽपि वक्तुं शक्नोति। का प्रत्ययः अपि अस्ति न वा? नैके स्वार्थिकाः प्रत्ययाः सन्ति। ह्रस्वः ह्रस्वकः, ह्रस्वः कुटी कुटीरः। कुटीरः इत्यस्य अर्थः कः? कुटिया कुटीरः इत्यस्यापि अर्थः हिन्दीभाषायां कुटिया इत्येव। कुटी कुटीरः इत्यनयोः मध्ये कः अर्थः? ह्रस्वा कुटी कुटीरः। लघ्वी कुटी अस्ति चेत् कुटीरः इति उच्यते, महती कुटी अस्ति चेत् कुटी। तस्मात् स्वार्थिकाः नाना प्रत्ययाः सन्ति। वृषः इत्यस्य कः अर्थः? वृषः एव। वृषभः इत्यस्य कः अर्थः? वृषः एव। बालः इत्यस्य अर्थः कः? बालः। बालकः इत्यस्य अर्थः? बालकः एव। तस्मात् अत्र यः कः प्रत्ययः अस्ति सः स्वार्थिकः अस्ति। बालः बाला इति वक्तुं शक्यते न वा? तथापि बालकः बालिका, द्वयोः अर्थयोः मध्ये भेदः अस्ति वा? नास्ति। तर्हि अत्र यः कः प्रत्ययः अस्ति सः अत्यन्त स्वार्थिकः अस्ति। एवं च उभकौ इति प्रयोगस्य सिद्धिः स्वार्थिकेन का प्रत्ययेन भविष्यति? अर्थस्य तु भेदः नास्ति, केवलम् उभकौ इति प्रयोगः साधनीयः अस्ति। तर्हि उभ शब्दात् का प्रत्ययं कृत्वा उभक इति भविष्यति, तस्मात् औ द्विवचने उभकौ इति भविष्यति। ततश्च इदमपि फलं नास्ति। नास्ति चेत् सर्वादिगणे उपशब्दस्य पाठस्य किं फलम्? तदा वदति स्वार्थिकेन का प्रत्ययेन उभकौ इति प्रयोगस्य सिद्धिः भवितुं। कुतः? उपशब्दात् यदा द्विवचनपरः न भवति, उपशब्दात् परं यदि द्विवचनं नास्ति चेत् तत्र एकः अयच् प्रत्ययः भवति। यथा उभयतः, उभयत्र। उपशब्दात् यदि त्रल प्रत्ययः क्रियते अथवा तसिल प्रत्ययः क्रियते चेत् उभत्र इति न भवति, उभतः इति न भवति, उभयतः भवति। कुतः? नियमः अस्ति द्विवचन परत्वाभावे द्विवचन उभशब्दात् अयच् प्रत्ययः भवति। द्विवचन प्रत्ययः परे नास्ति चेत् भवति, द्विवचनं परे अस्ति चेत् अयच्। अतः उभौ उभौ उभाभ्याम् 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 उभयोः उभयोः इत्यत्र अयच् नास्ति, किन्तु उभयता उभयत्र इत्यत्र तु अयच् अस्ति। एवं च यदि उभशब्दात् का प्रत्ययं कुर्मः, उभशब्दात् एवं च उभ का औ इति स्थितिः भविष्यति न वा? अत्र उभशब्दात् द्विवचन प्रत्ययः परः अस्ति वा? नास्ति। मध्ये
स्वार्थिकस्य क प्रत्ययस्य व्यवधानम् अस्ति। ततश्च अयच् स्यात्। अयच् स्यात् चेत् उभकौ इति प्रयोगः न स्यात्। अस्माकं कः प्रयोगः इष्टः? उभकौ इति प्रयोगः इष्टः। तदर्थम् अकच् प्रत्ययः कर्तव्यः। किम्? तदुच्यते, तत् सर्वम् उच्यते मे। अकच् प्रत्ययः यदा भवति, अकच् प्रत्ययः अथ च का प्रत्ययः इत्यनयोः मध्ये कः भेदः अस्ति? तर्हि अकच् तेः प्राक् भवति। प्राक् भवति चेत् एकः नियमः अस्ति, तन्मध्ये पतितः तद्ग्रहणेन गृह्यते। अकच् प्रत्ययः उभशब्दस्य मध्ये पतितः भवति, तेः प्राक् भवति। एवं च उभशब्देन उभ इत्यस्यापि ग्रहणं भवति, उभक इत्यस्यापि ग्रहणं भवति। एवं च उभक इति शब्दः अपि उभशब्दः एव। ततश्च उभक औ इति यदा उच्यते तदा अत्र उभशब्दात् द्विवचन प्रत्ययः परः अस्ति। अतः अकचि कृते तु अयच् न भवति। का प्रत्ययः क्रियते चेत् अयचः प्रसङ्गः अस्ति। केन सूत्रेण तत् अहं वदिष्यामि। एवं च उभकौ इति प्रयोगस्य सिद्धिः अकच् प्रत्ययं विना भवितुं नार्हति। अकच् प्रत्ययश्च सर्वनाम संज्ञां विना भवितुं नार्हति। तस्मात् उभशब्दस्य अवश्यं सर्वनाम संज्ञा कर्तव्या अस्ति। अतः तस्य सर्वादिगणे पाठः सफलः अस्ति। तस्य एव पाठस्तु उभकौ इति अकच् अर्थः न च का प्रत्ययेन इष्टसिद्धिः द्विवचन परत्वाभावेन उभयतः उभयत्र इत्यादौ एव अयच् प्रसङ्गात्। कुत्र उक्तं द्विवचन परत्वाभावे अयच् भवति? तर्हि भाष्यवचनमस्ति उभयोन्यत्र। अन्यत्र इत्यस्य अर्थः अस्ति द्विवचन परत्वाभावे उभयः इति भवति। द्विवचन परे अस्ति चेत् अयच् न भविष्यति। एवं उभय शब्दस्य द्विवचनं नास्ति इति कैयटः अस्ति इति हरदत्तः। एवं उभ शब्द विषयकः मूलस्य विचारः अस्ति। सम्प्रति वयं प्रौढमनोरमां विचारयामः। अवगच्छति भवती? भवती अवगच्छति न वा? इत्युक्ते शेखरः न पठितः, किन्तु वर्णसमाम्नायस्तु पठितः स्यात्। तत्र एते विचाराः आगच्छन्ति। प्रातिपदिक विभक्तिः कुतो न, सन्धिकार्यं कुतो न, तर्हि विभक्तिः कुतो न, अस्य किम् उत्तरं? तत्र एते विषयाः सन्ति। अस्तु, 35 अधुना मूलं पश्यन्तु। 5 च 30 चेति द्वन्द्वः। 5 + 30 इति तत्पुरुषो वा। अवगतम्? अधुना केनचित् व्याख्याकारेण उक्तम् अत्र तत्पुरुषः स्वीकर्तुं न शक्यते। तेषां वचनम् अत्र लिखति। यत्तु प्रत्याहाराः 140 इति अस्ति न वा? तर्हि प्रत्याहाराः 140 इति प्राचो ग्रन्थं व्याचक्षाणैः उक्तं। नायं मध्यम पदलोपी तत्पुरुषः। नायं 140 इत्यत्र मध्यम पदलोपी तत्पुरुषः न संभवति। तर्हि अत्रापि 35 इत्यत्रापि मध्यम पदलोपी तत्पुरुषः भवितुं
किं कारणं तर्हि ते कारणं लिखन्ति तथा सति राजन्य बहुवचन द्वन्द्वेन्धक वृष्णिषु इत्यनेन पूर्वपद प्रकृति स्वरः क्रियते ततः परम् अस्ति संख्या तस्मिन् सूत्रे पूर्वस्मात् सूत्रात् द्वन्द्वे इति गच्छति तर्हि संख्यान्तः यः द्वन्द्वः अस्ति तत्र पूर्वपद प्रकृति स्वरः भवति यदि तत्पुरुषः स्यात् तर्हि पूर्वपद प्रकृति स्वरः न स्यात् अत्र च पूर्वपद प्रकृति स्वरः इष्टः अस्ति तस्मात् द्वन्द्वः एव स्वीकर्तव्यः इति तैः उक्तम् तदा अस्माभिः इदं वक्तव्यम् अवश्यं यत्र द्वन्द्वविषयकः स्वरः इष्टः अस्ति तत्र द्वन्द्वं स्वीकुर्वन्ति किन्तु लौकिकेषु प्रयोगेषु तु स्वरस्य समस्या नास्ति अतः अस्माभिः यत्र 35 छात्राः गच्छन्ति इति उक्तं तदानीं तत्र तत्पुरुषः स्वीकर्तुं न शक्यते स्वरः न स्यात् इति कथनस्य कः अभिप्रायः अस्माकं स्वरः तत्र इष्टः नास्ति वैदिकेषु प्रयोगेषु स्वरस्य अवश्यम् अवधानं भवति अतः वेदे यदि 35 इत्यस्य प्रयोगः अस्ति तत्र च पूर्वपद प्रकृति स्वरः एव इष्टः अस्ति तर्हि तत्र अवश्यं द्वन्द्वः वक्तव्यः किन्तु सर्वादयश्च 35 इति भट्टोजी दीक्षितानां वचने स्वरस्य तु तथा क्लेशः नास्ति मास्तु पूर्वपद प्रकृति स्वरः तेन कः क्लेशः अर्थः विद्यते वा न विद्यते अतः समासभेदे सति स्वरभेदः संभवति प्रकृते यदि द्वन्द्वस्य स्वरः न स्यात् चेदपि कोऽपि क्लेशः नास्ति अतः स्वरभेदात् तत्पुरुषः नैव स्वीकर्तुं शक्यते इति कथनस्य किमपि फलम् अतः उभयथापि अत्र समासस्य वर्णनं संभवति संख्या इति विधीयमानः पूर्वपद प्रकृति स्वरो न स्यात् तस्मात् समाहार द्वन्द्वः एव अयम् इति वदन्ति तद् परं वयं पठिष्यामः पूर्वपद प्रकृति स्वर पूर्वपदे यथा प्रकृति अस्ति तदनुसारं स्वरस्य निर्धारणम् अस्ति स्वरे महान् क्लेशः अस्ति तब कथम पूर्वपद प्रकृति स्वरः उत्तरस्य कथं जातं तत् किञ्चित् क्लेशाय अस्ति ततश्च ते किं वदन्ति 140 इत्यत्र समाहारद्वन्द्वः एव अस्ति तदा कश्चित् प्रष्टुं शक्नोति समाहारद्वन्द्वः अस्ति चेत् स्त्रीत्वं कथम् 140 इति शब्दः क्लीबलिङ्गः अस्ति वा स्त्रीलिङ्गः अस्ति 20 इत्यतः आरभ्य 21 इत्यादयः शब्दाः सन्ति ते स्त्रीलिङ्गाः भवन्ति तर्हि यदि समाहारद्वन्द्वे तु क्लीबलिङ्गस्य प्रयोगः भवति अत्र तु स्त्रीत्वं कथं तर्हि ते वदन्ति एवं नास्ति लिङ्गम् अशिष्यं लोकाश्रयत्वात् लिङ्गस्य लिङ्गकार्यं तु लोकाश्रयम् अस्ति अतः यद्यपि समाहारद्वन्द्वे क्लीबत्वं भवति किन्तु 21 इत्यादौ तु यद्यपि समाहारद्वन्द्वः अस्ति तथापि स्त्रीत्वं लोकात् अङ्गीक्रियते अतः 140 इत्यादौ द्वन्द्वः एव स्वीकर्तव्यः तत्पुरुषः नैव स्वीकर्तव्यः इति केचित् वदन्ति किम् एवमस्ति 35 इति पदस्य प्रयोगः भट्टोजी दीक्षितैः कृतः तत्र तैः समाहारद्वन्द्वः अपि स्वीकृतः तत्पुरुषः अपि भवितुम् अर्हति इति उभयथापि व्याख्यानं कृतं किन्तु कैश्चित् विद्वद्भिः उच्यते यत् एवं भूतेषु प्रयोगेषु तत्पुरुषः स्वीकर्तुं नैव शक्यते कुतः तर्हि
काशिकायां प्रत्याहाराः एकचत्वारिंशत् इति प्रयोगः अस्ति। एकचत्वारिंशत् इत्यत्र कः समासः तर्हि तैः उक्तं द्वन्द्वः एव। द्वन्द्वः तत्पुरुषः स्वीकर्तुं न शक्यते। किं कारणं? यदि तत्पुरुषः स्यात् तर्हि अत्र द्वन्द्वस्य यः स्वरः इष्टः अस्ति सः न स्यात्। संख्या इत्यस्मिन् सूत्रे द्वन्द्वे इत्यस्य अनुवृत्तिः भवति, अतः पूर्वपद प्रकृति स्वरः द्वन्द्वे एव भवति तत्पुरुषे। अस्माकं द्वन्द्वस्य स्वरः इष्टः अस्ति, तस्मात् अत्र द्वन्द्वः एव स्वीकर्तव्यः, तत्पुरुषः न स्वीकर्तव्यः इति तैः व्याख्याकृतभिः उक्तम्। तत्पुरुषे तत्पुरुषस्य स्वरः भवतु, अस्माकं कस्य स्वरः इष्टः अस्ति? द्वन्द्वस्य, अतः द्वन्द्वः एव स्वीकार्यः तत्पुरुषः। तदा भट्टोजी दीक्षिताः वदन्ति भोः तत्पुरुषस्य कश्चित् भिन्नः स्वरः, द्वन्द्वस्य कश्चित् भिन्नः स्वरः। समासभेदः भवति चेत् स्वरभेदः भवितुम् अर्हति। यदि एकचत्वारिंशत् इत्यत्र द्वन्द्वः स्यात् तर्हि द्वन्द्वस्य स्वरः, तत्पुरुषः स्यात् तर्हि तत्पुरुषस्य स्वरः। यदि मदीये प्रयोगे मया तत्पुरुषः स्वीकृतः, तत्र द्वन्द्वस्य स्वरः न भविष्यति चेत् कः क्लेशः? क्लेशः नास्ति। लौकिकेषु प्रयोगेषु तु स्वरस्य तथा परिवर्तने कोऽपि क्लेशः न भवति, स्वरस्य तथा उपयोगः अपि नास्ति। अतः तत्पुरुषः स्वीक्रियते चेत् तत्पुरुषस्य स्वरः भविष्यति, द्वन्द्वः स्वीक्रियते चेत् द्वन्द्वस्य स्वरः भविष्यति। यस्य यथा अपेक्षा अस्ति सः तथा समासं करिष्यति। भवान् कथं वदति यत् समाहारः द्वन्द्वः एव न तु तत्पुरुषः भविष्यति इति वक्तुं शक्यते वा? तत्पुरुषः भविष्यति, तेन द्वन्द्वस्य स्वरः न भविष्यति, मास्तु द्वन्द्वस्य स्वरः। तदेव सः वक्तुम् इच्छति, तदेव लिखितम्। यत्तु प्रत्याहाराः एकचत्वारिंशत् इति प्राचः ग्रन्थं व्याचक्षाणैः उक्तं, नायं मध्यम पदलोपी समासः। कुतः न? तर्हि कारणं दर्शितं। तथा सति राजन्य बहुवचन द्वन्द्वेन्धक वृष्णिषु इत्यस्मिन् सूत्रे यद् द्वन्द्वे इति पदमस्ति तस्य संख्या इत्यस्मिन् सूत्रे अनुवृत्तिः भवति। तस्मात् संख्या इति सूत्रेण विधीयमानः पूर्वपद प्रकृति स्वरः न स्यात्। यदि तत्पुरुषः स्यात् तर्हि पूर्वपद प्रकृति स्वरः कुतः? पूर्वपद प्रकृति स्वरः कुत्र भवति? द्वन्द्वे एव भवति। तस्मात् समाहार द्वन्द्वः एव अयम्। तर्हि समाहार द्वन्द्वः अस्ति चेत् क्लीवत्वं स्यात्, किन्तु एकचत्वारिंशत् अत्र तु अयं शब्दः स्त्रीलिङ्गः इति उच्यते, तर्हि एकविंशतिः इत्यादौ नपुंसकत्वं तु न भवति। कुतः? लोकाश्रयत्वात् लिङ्गस्य इत्युक्ते लिङ्गे परिवर्तनं भवितुम् अर्हति। सामान्येन उक्तमस्ति समाहारद्वन्द्वः क्लीबलिङ्गः भवति, कदाचित् वैपरीत्यं भवितुम् अर्हति, तेन कोऽपि दोषः न भवति इति। एवं च एकविंशतिः इत्यतः आरभ्य एकविंशतिः द्वाविंशतिः इत्यादौ समाहारद्वन्द्वः एव स्वीकर्तव्यः, कदापि तत्पुरुषः न स्वीकर्तव्यः इति कैश्चित् व्याख्याकृतभिः उक्तम्। तदुपरि भट्टोजी दीक्षिताः वक्तुम् इच्छन्ति यत् मया इदं नोच्यते यत् समाहारद्वन्द्वः भवितुं नार्हति। अवश्यं समाहारद्वन्द्वः भवितुम् अर्हति, किन्तु तत्पुरुषोऽपि भवितुम् अर्हति। समासभिन्नः भवति चेत् स्वरभेदोऽपि भवितुम् अर्हति। स्वरभेदात् तत्र तत्पुरुषः नैव स्वीकर्तुं शक्यते इति तु केनापि वक्तुं न शक्यते। अतः एतेषु शब्देषु उभयथापि समासः अस्माभिः स्वीकर्तुं शक्यः अस्ति। तच्चिन्त्यं स्वरभेदे समासभेदेन स्वरभेदे इष्टापत्तेः तथा च बहुब्री भाष्यकारेणापि अत्र उभयथापि समासः स्वीकृतः अस्ति। तद् भाष्यवचनं ददाति। किम्? भोः 35 यथा अस्ति तथैव 1 चत्वारिंशत् अस्ति।
तैः उक्तम् अत्र तत्पुरुषः न स्वीकर्तव्यः, तेन अर्थभेदः भवति इति नोक्तं, स्वरभेदः भवति। अस्माभिः उच्यते भवतु नाम स्वरभेदः। यदि तत्पुरुषः अङ्गीक्रियते चेत् 140 इत्यस्य अर्थः 100 इति भवति वा? अर्थस्तु न विद्यते। स्वरः भिद्यते चेत् भिद्येत, अस्माकं तेन विरोधः नास्ति। अतएव भाष्यमपि प्रमाणम् अत्र वदति। तथा च बहुप्रियौ संख्ये इति सूत्रे संख्यायास्तत्पुरुषस्योपसंख्यानं निस्त्रिंशाद्यर्थम् अन्यत्र अधिक लोपात् इति वार्तिकं व्याचक्षाणो भाष्यकारः आह एकाधिका विंशतिः एकविंशतिः एकाधिका विंशतिः द्वाविंशतिः इत्यादि। तर्हि भाष्यकारेण स्वयम् अत्र मध्यम पदलोपी समासः स्वीकृतः अस्ति। अतः एकविंशतिः द्वाविंशतिः त्रयोविंशतिः एकचत्वारिंशत् द्विचत्वारिंशत् द्विचत्वारिंशत् इति भवति, द्वाचत्वारिंशत् इति वा? द्विचत्वारिंशत् इति भवति। तत्र आकारः कुतो न? द्वयष्टनः संख्यायाम् बहुव्रीहियसित्योः इति मन्यं सूत्रमस्ति। अस्तु, तर्हि एतेषु शब्देषु उभयथापि समासः वक्तुं शक्यः अस्ति। अवगतम्? तच्चिन्त्यम् इत्युक्ते ययुक्तं समाहारद्वन्द्वः एव तत्कथनं चिन्त्यमस्ति। एव इत्यनेन किं सूचितं? मध्यम पदलोपी तत्पुरुषः वक्तुं न शक्यते। किन्तु कथं वदति? भाष्यकारेण मध्यम पदलोपी समासः स्वीकृतः अस्ति, भवान् वदति न भविष्यति, तर्हि इदं तु अनुचितम्। अतः एकविंशति इत्यादयः ये शब्दाः सन्ति, समस्त शब्दाः, तत्र द्वन्द्वः अपि स्वीकर्तुं शक्यते, मध्यम पदलोपी तत्पुरुषः अपि स्वीकर्तुं शक्यते। समासभेदे सति स्वरभेदः सम्भवति। लौकिकेषु प्रयोगेषु स्वरभेदेन कोऽपि क्लेशः नास्ति। वैदिक प्रयोगः अस्ति चेत् तत्र यथा स्वरः अस्ति तथा समासः अस्माभिः स्वीकर्तव्यः। तत्र तु अस्माकं कल्पनया किमपि न भवति। अवगतम्? उपशब्दो द्वित्वविशिष्टस्य वाचकः अतएव नित्यं द्विवचनान्तः। ततः अधुना लिखति अतएव द्वयोः द्विवचनस्यैव न्याय्यत्वात् इति भावः। द्वयोः वाचकः अस्ति, द्वित्वविशिष्टस्य वाचकः अस्ति चेत् द्वित्वविवक्षायां द्विवचनमेव भवति। अतः नित्यं द्विवचनान्तः। ननु एवं सर्वादिषु पाठो व्यर्थः। यदि नित्यं द्विवचनान्तः चेत् सर्वादिषु पाठः व्यर्थः। तथा द्विवचने सर्वनाम संज्ञा निमित्तकं किमपि कार्यं नास्ति। ननु एवं सर्वादिषु पाठो व्यर्थः सर्वनाम कार्याणाम् इस्मै इत्यादीनां द्विवचने अभावात्। सर्वनाम संज्ञा निमित्तकं कार्यं द्विवचने न दृश्यते। अतः उपशब्दस्य सर्वनाम संज्ञायाः प्रयोजनं नास्ति। अतः सर्वादिषु पाठः व्यर्थः। न च उभाभ्यां हेतुभ्याम् उभयोः हेतोः इत्यत्र सर्वनाम्नस्तृतीया च इति पाक्षिक तृतीया तत्फलम् इति उक्तम्। सर्वनाम्नस्तृतीया च इत्यनेन तृतीया यथा भवेत् तदर्थं सर्वनाम संज्ञा अपेक्षिता अस्ति। तर्हि तदर्थमपि सर्वनाम संज्ञा अपेक्षिता नास्ति। निमित्त कारण हेतुषु सर्वासां प्रायदर्शनम् इति वार्तिकेन गतार्थत्वात्। अनेन वार्तिकेन तृतीया भविष्यति सर्वनाम संज्ञां विनापि। अतः तृतीयार्थमपि सर्वनाम संज्ञा अपेक्षिता नास्ति। तत्सूत्रं तु अवश्यं व्यर्थं भवति। अतः इत्युक्ते तदेव इदं ज्ञापयति असर्वनाम संज्ञेभ्यः प्रथमा द्वितीये न भवतः एवं तस्य फलम् अस्ति। अथवा सूत्रस्यैव विस्तारः अस्ति। वार्तिकम् इदं सूत्रस्यैव प्रपञ्चभूतम् अस्ति, तस्य किमपि फलम् अधिकं नास्ति। न च वृत्तिकृता सर्वनाम्नस्तृतीया च इति सूत्रे पठितत्वात् इदं वार्तिकं सर्वनाम संज्ञा सापेक्षम् इति वाच्यम्।
केनचिदुक्तं सर्वनाम्नस्तृतीया च इत्यस्मिन् सूत्रे एव निमित्तकारणहेतुषु सर्वासां प्रायदर्शनम् इति वार्तिकं पठितमस्ति। अतः अनेन वार्तिकेन अपि सर्वनामसंज्ञकेभ्यः एव शब्देभ्यः एताः विभक्तयः भवन्ति। अतः एतस्य वार्तिकस्य प्रवृत्तये अपि सर्वनामसंज्ञा अपेक्षिता अस्ति। तर्हि इति न वक्तव्यम्। वृत्तिकारेण सर्वनाम्नस्तृतीया च इत्यस्मिन् सूत्रे इदं वार्तिकं पठितं, किन्तु वस्तुतः तु हेतौ इति सूत्रे अस्ति। कस्मिन् सूत्रे अस्ति? हेतौ। अतः अस्य वार्तिकस्य प्रवृत्तये सर्वनामसंज्ञायाः कापि आवश्यकता नास्ति। न च वृत्तिकृता सर्वनाम्नस्तृतीया च इति सूत्रे पठितत्वात् इदं वार्तिकं सर्वनामसंज्ञा सापेक्षम् इति वाच्यं भाष्ये हेतौ इति सूत्रे तस्य पठितत्वात्। अतएव अन्येन कारणेन वसति। अन्येन अत्रापि तृतीया सिद्ध्यति। यदि वार्तिकेन सर्वनामसंज्ञकेभ्यः एव शब्देभ्यः तृतीया स्यात् तर्हि अन्येन कारणेन वसति इत्यत्र तृतीया, किन्तु अत्रापि तृतीया भवति। अतः वार्तिकं सर्वनामसंज्ञा निरपेक्षम् अस्ति। एवं च उभाभ्यां कारणाभ्यां वसति इत्यादौ अपि निमित्तकारणहेतुषु सर्वासां प्रायदर्शनम् इति वार्तिकेन विभक्ति विधानं भविष्यति। तदर्थं सर्वनामसंज्ञायाः प्रयोजनम्। अतएव अन्येन कारणेन वसति अन्नस्य कारणस्य इत्युदाहृतं हरदत्तेन इत्याशंक्य आह। एवं च सर्वनामसंज्ञायाः किमपि फलं नास्ति तर्हि किमर्थम्? अतः सर्वं विचिन्त्य भट्टोजी दीक्षितः सिद्धान्तभूतं समाधानं ददाति। तस्य इह पाठस्तु अकजर्थः। अधुना तर्हि अत्र विरमामः। इत्युक्ते प्रसङ्गः समाप्तः अस्ति। एवं च उपशब्दस्य सर्वनामसंज्ञायाः फलं किमस्ति? अकच् सिद्धिः फलम् अस्ति। न पुनः पुनः वदतु। तस्मै यन्त्रं ददातु। सर्वनाम्नस्तृतीया च इति एतस्य किमर्थम् आगतम् उपशब्दात् किं सम्बन्धः वर्तते? सर्वनाम्नस्तृतीया च इति सूत्रस्य अर्थः कः? सर्वनामसंज्ञकेभ्यः शब्देभ्यः तृतीया भवति। अतः उपशब्दस्य सर्वनामसंज्ञा भविष्यति चेत् तृतीया भविष्यति। अतः तृतीया भवेत्। इदमेव उपशब्दस्य सर्वनामसंज्ञायाः फलम् इति केनचित् उक्तम्। तदुपरि भट्टोजी दीक्षितः वदति तदर्थं वार्तिकमस्ति। वार्तिकेन भविष्यति। सूत्रेण मास्तु तृतीया। उभाभ्यां हेतुभ्याम् इति प्रयोगः एव इष्टः अस्ति। तत्प्रकारान्तरेण सम्भवति। अवगतम्? किं लिखितमस्ति? अतः इदं अतएव भट्टोजी दीक्षितः यदि किमपि वार्तिकं लिखति चेत् तेन तस्य वार्तिकस्य स्थानम् इदम् इति अस्माभिः नाङ्गीकर्तव्यम्। इदं वार्तिकं कस्य सूत्रस्य अस्ति इति तु अस्माभिः भाष्येन निर्णयः कार्यः। भाष्यकारेण तत्र इदं वर्णितं हेतौ इति सूत्रे। भट्टोजी दीक्षितः इदं वार्तिकं हेतौ तु तृतीया भवत्येव। अतः तत्र त्यक्त्वा यदा षष्ठी विभक्ति आगता तस्मिन् प्रसङ्गे वर्णितवान् तावदेव। तेन कोऽपि विरोधः नास्ति। कदाचित् भाष्ये भट्टोजी दीक्षितः झलां जसि इति सूत्रं झलां जसवन्त इति सूत्रं संधि प्रकरणे अपि वर्णितवान्, पुनः हल संधि प्रकरणे अपि लिखितवान्। तेन भवतु नाम सूत्रं तु एकमेव अस्ति। अवगतम्? अस्तु, नमः सर्वेभ्यः।
अधुना अत्रैव विरमामः। पुनः अद्य